अस्य वामस्य पलितस्य होतस्तस्य भ्राता मध्यमो अस्य स्नाः तृतीयो भ्राता घृतपृष्ठो अस्यात्रावस्यम् विस्पतिम् सप्तपुत्रम् सप्तयुञ्जन्तिरथमेकचक्रमेको अश्वो वहति सप्तनामा तृणाभिचक्रमचरमनर्वम् यत्रेम विश्वाभुवनाधितस्तुः इमाम् रथमधिजे सप्ततस्तुः सप्तचक्रम् सप्तवहन्त्यश्वाः सप्तस्वसारो अभिसन्नवन्ते यत्र गवाम् निहिता सप्तनाम ओदजविषः प्रथमम् जायमानमस्सन्वन्तम् यद नस्ता बिभर्ति भूम्यासुरसृगात्मा क्वस्मित्को विद्वाम् समुपगात् पृष्टो मेतत् आकपृच्छामि मनसा बीजानम् देवानामेनानिहिता पदानि वत्से भष्कयेभिः सप्ततन्तोऽन्वितत्मिरे कवचभो तवाहु अधीलित्वाम् चिकिदुषस्ति तत्र कवीन् पृच्छामि विद्वनेन विद्वान् निजस्तस्तम् भरलिकालजाम् सिजस्य रूपे किमपि स्विदेकम् जिगब्रवीद्विजयी मङ्गवेदास्य वामस्य निहितम् पदम् वेः शीर्ष्णः क्षीरम् दुःकृते गावो अस्य बभ्रिम्वसानामुदकम् पदावोः माता पितरमृतावभाजदीर्जग्रे मनसा सङ्गिजग्मे साभीभत्सर्गर्भरसानि विघ्रानवस्वन्तजिदूपवाकमीयोः युक्ता मातासीद्धुरिदक्षिणाया अतिष्ठद्गर्भो वृजनेष्वन्तः अमीमे द्वत्सो अनुगाम पश्यद्विश्वरूप्यम् त्रिषु योजनेषु तिस्रो मातृस्त्रीम् पितॄन् बिभ्रते कूर्ध्वस्तस्थौमेवग्लापयन्ति मन्त्रयन्ते दिवो अमुष्य पृष्ठे विश्वविदम् वाचमविश्वमिन्वाम् द्वादशानम् नहि तज्जराजवर्वर्ति चक्रम् परिज्यामृतस्य आपुत्रा अग्ने मिथुनासो अत्र सप्तशतानि विंशतिश्च दशतुः पञ्चपादम् पितरम् द्वादशाकृतिम् दिवाहुः परे अर्धे पुरीषिणम् अथेवे अन्य उपरे विदक्षणम् सप्तचक्रेषलराहुरर्पितम् पञ्चारे चक्रे परिवर्तमाने तस्मिन्नातस्थुर्भुवनानि विश्वाः तस्य नाक्षस्तप्यते भूरि भारस्वनादेवनशीर्यते सनाभिः सनेमि चक्रमजरम् विवावृतमुत्थानायाम् दृढयुक्ता वहन्ति सूर्यस्य चक्षुरजसैत्यावृतम् तस्मिन्नार्पिता भुवनानि विश्वाः साकञ्जानाम् सप्तशमाहुरे गजम् षडिज्यमारिषयो देवजाजिति एषामिष्टानि विहितानि धामसस्थात्रेणेदन्ते विकृतानि रूपसः स्त्रियः सतीस्ताम् ओमे पुंसाहुः पश्य दक्षन्नान्न विचेददन्धः रवैर्यः पुत्रः स यीमाचिकेतयस्तावीजानात् स पितुष्पिता सत् अवः परेण परयेणावरेण पदा वत्सम् बिभ्रति गौरुदस्तात् सा तद्वीचीकाम् स्विदर्थम् परागात्मस्वित्सूतेन हि यूथे अन्तः अवः परेण पितरम् यो अस्यानुवेद परयेणावरेण कवीयमानः कजिह प्रवोचद्देवम् मनः कुतो अधिप्रजातम् ये अर्वाञ्चस्ताम् उपराजाहुर्ये पराञ्चस्ताम् अर्वाच आहुः इन्द्रश्चया गत्रतः सोमतानि धुरानयुक्ता रजसो वहन्ति द्वासु पर्णा सयुजा सखा जातमानम् वृक्षम् परीषस्व जाते तयोरन्यः पित्वलम् स्वाध्वत्तरस्वन्नन्यो अभिजागसीति यत्रासु पर्णा अमृतस्य भागमनिवेशम् विदधा विस्फरन्ति
इलो विश्वस्य भुवनस्य गोपाः समाधीरः पाकमत्राविवेश यस्मिन् वृक्षे मध्वतः सुपर्णानि विशन्ते सुपते चाधिविश्वे तस्येदाहुः पिप्पलम् स्वाद्वग्रे तन्नोन्न सद्यः पितरम् न वेद यद्गायत्रे अधिगायत्र माहीतम् त्रैष्टुभाद्वात्रैष्टुभम् निरलक्षत यद्वाजगज्जगत्याहीतम् पदम् ययुक्तद्विदुस्ते अमृतत्वमानसुः गायत्रेण प्रतिमिमीते अर्कमर्केण सामत्रैष्टुभेन वाकम् वाकेन भाकम् द्विपदा चतुष्पदाक्षरेण मिमते सप्तवाणीः जगता सिन्धुम् दिव्यस्तभाजद्रथम् तरे सूर्यम् पर्यपश्यत् गायत्रस्य समिधस्तिस्राहुस्ततो बह्ना प्रेरिते महित्वा उपक्वये सुदुधाम् धेनुमेताम् सुभस्तो गोधुकुततो हतेनाम् श्रेष्ठम् समम् स वितासा विषन्नोभिद्धो घर्मस्तदृषु प्रवोचम् गृह्णन्वतीव सुपत्नीव सूनाम् वत्समिच्छन्ति मनसाभ्यागात् दुरामश्विभ्याम् वयो अग्नेयम् सावर्धताम् महते सौभागाय गौरमी मेदनु वत्सम् विशन्तम् मूर्धानम् हिङ्गकृणोन्मातबाहु श्रुत्वानम् घर्ममभिवावसानामिमातिमायुम् भजते पयोभिः अयम् सतिम् तेजेन गौरभीवृतामिमातिमायुम् धसनावधिश्रुता साधित्यभिर्निहितकारमत्यम् विद्युद्भवन्ती प्रतिवौरिमौहत अनच्छाये दुरगातु जीवमेजध्रुवम् मध्यापस्यानाम् जीवो मृतस्य चरति स्वधाभिरमत्यो मत्येनाशयोनिः अपश्यम् गोपामनीपद्यमानमाचपराचपतिभिः सरन्तम् सध्रीजीश्वरिषूजीर्वसानावारीमत्तिभुवानेष्वन्तः ययीम् चकारणसो अस्य वेदययीम् ददर्शहिर्हिन्नु तस्मात् समादर्यो नापरीवीतो अन्तर्बाहु प्रजानिर्वेदिमाविवेश यौर्मे पिता जनिकानाभिरत्र बन्धुम् मे माता पृथिवी महीयम् उत्तालयोस्तम्बो ओर्योनिरन्तरत्रा पिता दोहितर्गर्भमाधात् पृच्छामि त्वापरमन्तम् पृथिव्याः पृच्छामि यत्र भुवनस्य नाभिः पृच्छामि त्वा वृष्णो अश्वस्य नेतः पृच्छामि वाचः परमम् व्योम इयम् वेदिः परो अन्तः पृथिव्या अयम् चैद्यो भुवनस्य नाभिः अयम् सोमो वृष्णो अश्वस्य नेतो ब्रह्मायम् वाचः परमम् व्योम सप्तार्धगर्भभुवनस्य नेतो विष्णोस्तिष्ठन्ति प्रतिशालिधर्मणि ते धीतिभिर्मनसा देवी पश्चितः परिभुवः परिभवन्ति विश्वताः न विजानामि यदि भेदमस्मि निन्यः सन्नद्धो मनसा चरामि यदामागम् प्रथमजा ऋतस्यादिद्वाचो अश्नु मे भागमस्याः अपाङ्गेति स्वधया गृभीतो मत्यो मत्येः नाशयोनिः तास्वम् दाविषूचीनाः विजन्तान्या अन्यम् चैक्यर्नरिचैक्यरन्यम् ऋचो अक्षरे परमेव्यो मन्यस्मिन् देवाधिविश्वे निषेदुः यस्तन्न वेद किमृचकरिष्यति तद्विदस्तजिमे समासते सूर्यवसाद्भगवतीः भूया अथो वयम् भगवन्तः स्याम अद्भिर्णमग्ने विश्वदानीम् पिबसुद्धमोपरमाचरन्ति गौरीर्मे वाञ्छसलिलानिदक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमेव्योऽन्
तस्याः समुद्राधिविक्षरन्ति तेन जीवन्ति प्रतिशश्चतस्रः ततः क्षरत्यक्षरम् तद्विश्वमुपजीवति शकमयम् धूममारादपस्यम् विषुवता भरजेनावरेण उक्षाणम् कृष्णीमवजन्त वीरास्तानि धर्माणि प्रथमान्यासन् प्रजः केचिन ऋतुधा विचक्षते संवत्सरेव पतयेकयेषाम् विश्वमेको अभिचष्टे सचेभिर्ध्रादिरेकस्य ददृशेन रूपम् चत्वारिवात्परिमिता पदानितानि विदुर्ब्राह्मणायेव भीषिणाः गुहात्रीणि निहितारेऽङ्गयन्ति तुरीयम् वाचो मानुष्या वदन्ति इन्द्रम् मित्रम् वरुणमग्निमाधुरथो दिव्यस्य सुपर्णो गरुत्मान् एकम् सद्विप्रा बहुधा वदन् यज्ञम् जमम् मातरिष्वानमाहुः कृष्णम् विजानम् हरजः सुपर्णा अपोवसानादिममुत्पादन्ति आववृत्रान् सदनाधृतस्यादिधृतेन पृथिवीम् युज्यते द्वादशप्रथयश्चक्रमेकमन्त्रीणि लभ्यानि कपुतश्चीकेत तस्मिन् साकम् 300 षष्ट्यम् न चलाचलासाः तस्ते स्तनः सुसयोजो वाजो भूर्येण विश्वापुष्य शिवार्याणि यो रत्नधाव सुविद्यः सुतत्र सरस्वतितमिह धातवेकः यज्ञेन यज्ञमयजन्तु देवास्तानि धर्माणि प्रथमान्यासन् ते अनाकम् महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः समानमेतदूदकमुच्चैत्यवचाभिः भूमिम् पर्जन्याजिन्वन्ति दिवम् जिन्वन्त्यग्नयाः दिव्यम् सुपर्णम् वाजसम् बृहन्तमपाम् गर्भम् दर्शनमोषधीनाम् अभीमतो वृष्टिभिस्तर्पयन्तम् सरस्वन्तमपसेजो हवीमि